धर्मस्वरूपिणं सीतासमेतं श्रीरामचन्द्रप्रभुं वारं वारं प्रणम्य श्रीरामकर्णामृते अष्टादशतमोश्लोकः रामं राजशिखामणिं रघुपतिं देवारिदर्पापहम् लोकानां हितकारिणं गुणनिधिं कारुण्यपुण्योदयम् मुक्ता विद्रुमरत्नशोभिततनुं सौन्दर्यहस्ताम्बुजं कौसल्यातनयं भजामि सततं श्रीजानकीनायकम् रामं राजशिखामणिं रघुपतिं देवारिदर्पापहम् लोकानां हितकारिणं गुणनिधिं कारुण्यपुण्योदयम् मुक्ता विद्रुमरत्नशोभिततनुं सौन्दर्यहस्ताम्बुजं कौसल्यातनयं भजामि सततं श्रीजानकीनायकम्। अत्र भगवत्पादाः रामलक्ष्मणभरतशत्रुघ्नविश्वामित्रवसिष्ठादिपरिवृतं वामाङ्कस्थितां जानकीसमेतं श्रीरामचन्द्रं अस्मान् प्रति दर्शयन्ति। रामं राजशिखामणिं रघुपतिं देवारिदर्पापहं। राजशिखामणिं राजानां ऊर्ध्वस्थानीयः रामः, राजानां श्रेष्ठः रामः। तं रामं रघुनायकं रघुवंशनायकं रघुवंशाधिपतिं रघुपतिं देवारिदर्पापहं देवारिः असुराणां राक्षसानां दर्पम् अपहरति स भगवान्। तेषां गर्वं दर्पं दम्भम् इत्यादीनि दुर्गुणानि रामः भञ्जयति, भञ्जनं करोति। तं रामं लोकानां हितकारिणं राक्षसान् संहृत्य, राक्षसगुणान् संहृत्य सर्वलोकजनानां हितं करोति रामः। तं भगवन्तं श्रीरामं गुणनिधिं गुणानां निधिं कारुण्यपुण्योदयं उदयसमये सूर्यः बृहद्बिम्बेन प्रतिभाति। अत्र उष्णता न अनुभवामः, तथा कारुण्य अस्माकं पुण्यवशात् सः रामः करुणामूर्तिकरं करुणापूरितं मुखावलोकं मुखं अस्मान् प्रति दर्शयति। यथा सूर्योदयसमये सूर्यबिम्बं प्रतिभाति आह्लादं करोति, तथा करुणापूरितसदृशमुखेन रामः अपि अस्मान् पश्यति। तथाविधं श्रीरामं मुक्ताविद्रुमरत्नशोभिततनुम्। अत्र रामस्य
वपुं वर्णयित्वा महर्षयः कथयन्ति नीलमेघश्यामं श्रीरामं इति. किन्तु अत्र मुक्ताविद्रुम रत्नशोभिततनुं कथं शक्यते? मुक्तामणिः विद्रुममणिः सम्मेलनेन ईषत् पाटली वर्णं द्योतते. तथाविधं शरीरं रामस्य तथाविधं रामस्य शरीरं भवति. कथं रामस्य अंके सीता माता वर्तते. सीता मातुः वपुः तथैव ईषत् पाटल कुसुमवर्णशोभितं भवति. अतः तस्याः वपुः प्रकाशनेन रामस्य शरीरमपि तथैव प्रतिभाति. अतः मुक्ताविद्रुमरत्नशोभिततनुम् इति उक्तवन्तः भगवत्पादाः इत्यहं मन्ये. सौन्दर्यहस्ताम्बुजं तस्य रामस्य हस्तयुगलं हस्तं वरद अभयहस्तं कथं वर्तते? पद्मदळ कान्तियुतेन तस्य अभयहस्तं शोभते, सौन्दर्येण शोभते. तं रामं कौसल्यातनयं कौसल्यायाः पुत्रः तं रामं श्रीजानकीनायकं मङ्गलमूर्तिकरं रामं जानकीसमेतं सीतामातृसमेतं श्रीरामं सततं भजामि, अनवरतं अर्चयामि, स्मरामि इति भगवत्पादाः कथयन्ति. पुनः एकवारं रामं राजशिखामणिं रघुपतिं देवारिदर्पापहं लोकानां हितकारिणं गुणनिधिं कारुण्यपुण्योदयं मुक्ताविद्रुमरत्नशोभिततनुं सौन्दर्यहस्ताम्बुजं कौसल्यातनयं भजामि सततं श्रीजानकीनायकम्. सर्वं श्रीरामचन्द्रपरब्रह्मणे श्रीरामचन्द्रप्रभुपादारविन्दयोः समर्पयामि.